डाक्टर् भीमराव् अम्बेड्करः 14 अप्रिल् मासे 1918 वर्षे मध्यप्रदेशे महूनगरे जातः भारतरत्नं डाक्टर् भीमराव् अम्बेड्करः राजनीतिज्ञः, अर्थशास्त्री, विधिवेत्ता, समाजसेवकः च आसीत्। सः महारजातितः आसीत्। तस्मिन् काले महारजातिजनैः सह आर्थिक-सामाजिकभेदभावः भवति स्म। अम्बेड्करमहोदयः अपि एतेन दुर्व्यवहारेण पीडितः आसीत्। तथापि सः महान्तं सङ्घर्षं कृत्वा स्वयोग्यतायाः बलेन उच्चशिखरं प्राप्तवान्। सः संविधाननिर्माणसमित्याः अध्यक्षः आसीत्। अर्थात् संविधानलेखनं महोदयस्य नेतृत्वे एव अभवत्। सः भारतस्य प्रथमः नीतिन्यायमन्त्री च आसीत्। सः भारतस्य स्वतन्त्रतायाः कृते निम्नवर्गस्य उत्थानाय बहुकार्यं कृतवान्। सः संस्कृतानुरागी अपि आसीत्। सः संस्कृतभाषां राष्ट्रभाषां कर्तुम् अपि प्रस्तावं स्थापितवान्, किन्तु सः प्रस्तावः न पारितः। सः अस्पृश्यतायाः पीडितः भूत्वा अन्तिमसमये बौद्धधर्मं स्वीकृतवान्। अद्यापि भारतदेशे बहूनि स्मारकाणि, भवनानि, नगराणि, मार्गाः अम्बेड्करस्य नाम्ना प्रसिद्धाः सन्ति।